हरि ओं मां सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतः स्मृत्वा तत्तदसाङ्गुलं मा पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं माहुतामृतत्वशेषानो यदन्ये नातिरोहति एतावान् स महिमातोज्यायांश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्व उदयत्पुरुषः पादोस्येया भवत् पुनः ततो विक्रमं विक्रामत्शासनानशने अभि ततो विराडजाय तद्विराजो अधिपूरुषः स जातो अत्यरिचत पश्चात् भूमिमतो पुरः तस्माज्जन्यात् सर्वभूतः संवृतं प्रकदाज्यम पशूंस्तांश्चक्रे वायव्यानारण्याग्राम्याश्च जे तस्माज्जन्यात् सर्वभूतारिचः सायमानि जनिरे छन्दागुंसि जनिरे तस्माद्दजायत तस्मादस्व अजायन्त जे केचोभयादतः गावो हजनिरे तस्मात् अजावयः तञ्जनम्बरैः प्रोक्षन् पुरुषं जातमग्रतः तन्न देवा अयजन्त साध्यारिकयसजे यत्पुरुषं विददो कतिदा विकल्पयन्न मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्य पदव्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेषणो द्यौः समवर्तत पदव्यां भूमिर्दशस्रोत्रा तथा लोकान् न कल्पयन् यत्पुरुषेण हविका देवा जन्मतन्न तब्बसन्तोषासीदाजं गिरिखमेदमः शरद्धवे सप्ताशासन परिधयस्त्रे सप्तसमिधा कृताः देवा जज्जनन्तन्वाना अवन्नन् पशुं जनेन जन्मय जन्त देवास्तानि धर्माणि प्रथमान् न्यासन्न ते हनाकं महिमानः सचन्द जत्र पूर्वे शाब्दाः सन्ति देवाः।